अर्जुनकृता श्री दुर्गास्तोत्रं नमस्ते सिद्धसेनानि आर्येमन्दरवासिनी कपिले कपिलीकृष्णपिङ्गली भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते चण्डीचण्डी नमस्तुभ्यं वरवर्णिनी कात्यायनि महाभागी कराली विजय जय शिखिपिंच ध्वजधरे नाना भरण भूषिते अट्टशूलप्रहरणे खड्गकीटकधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासृत्प्रिये नित्यं कौसिकीपीतवासिनि अट्टहासे कोकमुखे नमस्ते स्तूरणप्रिये उमेशाकम्भरीश्वेते कृष्णे कैटभनासिनी हिरण्याक्षिविरूपाक्ष श्री सुधू माक्षी नमोस्तु वेदश्रुतिमहापुण्ये ब्रह्मन्ये जातवेदसी जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्याविद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकार स्वधा चैव कला काष्ठा सरस्वती सा वित्रीवेदमाता च तथा उच्यते स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादार्द्रणाजिरे कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् जमनी मोहिनी प्रभावती चैवा सावित्री जननी तथा तुष्टि पुष्टिधुतिर्दीती चंद्रादीवर्धिनी भूतिर्भूतिमता सख्यी हि सिद्धचारण श्रीमन्महाभारती भीष्मपर्वणि अर्जुनकृत श्रीदुर्गास्तोत्रम्